वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरु गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ षष्ठो अध्याय। श्री भगवान उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति य स संन्यासी च योगी च न निरग्निर्न चाक्रिय यं संन्यासमिति प्राहुर् योगं तं विद्धि पाण्डव न य संन्यस्त संकल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव समकारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्म सुनुसज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव यात्मनो बन्धुर् आत्मैवारिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णासुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिय युक्तः इत्युच्यते योगी समलोष्टास्म काञ्चनः श्रवन्मित्रारुदासीन मध्यस्थाद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततमात्मानं राशि स्थितः एकाके यत् चित्तात्मा निराशिरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजेन कुशोत्तरं तत्तैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रिय उपविश्यासने युञ्जात् योगमात्मा विशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरा सम्प्रेक्ष्य नासिकाग्रं त्वं निःसश्चानवलोकयन् प्रशान्तात्मा विगतभीर् ब्रह्मचारी वृते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्पर युञ्जन्नेवं स्नात्मानं योगी नियतमानसा शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नस्तस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशील्यस्य जागृतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्त मात्मन्नैवावतिष्ठते निःस्पृहा सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्तो नैङ्गते सोपमा स्मृतः योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुदं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् उद्दिग्रायमतीन्द्रियं वेत्ति यत्र न चैवायं स्तश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यन्ते नादिकं ततः यस्मिन् स्तोन दुःखेन गुरुणापि विचाल्यते तं विद्याद्दुःखसंयोग वियोगं योगसङ्गितं स निश्चयेन योक्तव्यो योगो निर्वीण चेतसा सङ्कल्प प्रभवान् कामा त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैशनैरूपर्मे बुद्ध्यादृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनस्तञ्चलमस्थिरं ततस्ततो नियमेकदात्मन्नेव वशं नयेत् प्रशान्तमनसं येन योगीनां सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्श अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनं यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति
सर्वभूतस्थितं यो महं भजते कत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः सामेन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलमि मनः कृष्ण प्रमाथि बलवद्धरं तस्याहं निग्रहं मन्ये वायोरिव स दुष्करं श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैरागेण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मति तस्यात्मना तु यतता शक्यो वाप्तुमुपायत अर्जुन उवाच ऐति श्रद्धयोपेतो योगाचलितमानस अप्राप्य योगसंसेद्धिं कां गतिं कृष्ण गच्छति कच्चिनो वैविभ्रष्ट छिन्ना ब्रह्मिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण क्षेतुर्महरस्य शेषतः त्वदन्य संशयस्यास्य चित्तानायुपपद्यति श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोका रुषित्वा शाश्वती समा शुचीनां श्रीमतां गेहि योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदैहिकं यत् तेज ततो भूय संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव दीयते यवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संस्कृतकिल्बिषः अनेकजन्मसंसिद्धस्ततो याति परां गतिं तपस्वीभ्योऽधिको योगी ज्ञानेभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद्योगी भवार्जुनः योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः स मे युक्ततमो मतः हरि ओं तत्सत् इति श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्री श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्याय श्रीकृष्णात्मस्तु शुभं भवतु हरये नमः हरये नमः हरये नमः।